सर्वमार्गेषु नास्तेषु कलौ च कलतर्पिणी पाषण्डप्रचुरे लोके कृष्ण एव गतिर्मम म्लेच्छाक्रान्तेषु देशेषु पापैकनिलयेषु च सत्क्रियाग्रलोकेषु कृष्ण एव गतिर्मम गङ्गादितीर्थपदेषु दुष्टैरेवावृतेषु तिरोहितादिदेवेषु कृष्ण एव गतिर्मम अहङ्कारविमूढेषु सत्सु पापानुवर्तिषु लाभपूजायत्नेषु कृष्ण एव गतिर्मम अपरिज्ञाननष्टेषु मन्त्रेष्वमतयोगिषु तिरोहितार्थदेवेषु कृष्ण एव गतिर्मम नानावादविनष्टेषु सर्वकर्मव्रतादिषु पाषण्डैकग्रयज्ञेषु कृष्ण एव गतिर्मम अजामिनादिदोषाणां नाशको भूमभरे स्थितः ज्ञापिताखिलमाहात्म्यं कृष्ण एव गतिर्मम प्राकृता सकला देवा प्रणीतानन्दकं बृहत् पूर्णानन्दो हरिस्तस्मै कृष्ण एव गतिर्मम विवेकधैर्यभक्त्यादि रहितस्य विशेषतः तापासक्तस्य दीनस्य कृष्ण एव गतिर्मम सर्वसामर्थ्यसहितः सर्वत्रैवाखिलार्थं शरणस्थसमुद्धारं कृष्णं विज्ञापयामः कृष्णाश्रयमृतं स्तोत्रं यः पठेत् कृष्णसन्निधौ तस्याश्रयो भवेत् कृष्ण इति श्रीवल्लभो।